अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभेक्षस्तरुतलवासः तदपि न मुञ्चत्याशापाशः कुरुते गङ्गा सागरगमनम् व्रतपरिपालनमथवा दानम् ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजललव कणिका पीता न कृदपि येन मुरारिसमर्चा तस्य करोति ययोऽपि न चर्चा भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति दृक् किं करणे।